श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु वाग्देव्यै नमः। ॐ नमो भगवते रुद्राय। अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कं नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणं वृषस्कन्धसमारूढम् उमादेहार्धधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यौ तिष्ठेतां, कर्णयोरश्विनौ तिष्ठेतां, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयो शिवाशङ्करो तिष्ठेतां, सर्वतो वायुस्तिष्ठतु, ततो वै सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु, सर्वेष्वङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु, मां रक्षन्तु। अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रुताः श्रोत्रं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रुताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रुताः शरीरं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रुताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रुतः बलकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो लक्ष्मीर्वा वृदानः अन्तस्तिष्ठस्त्वमृतस्य गोपाः। अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः। संकर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुषस एष रुद्रो देवता नमः शिवायेति बीजं शिवधरायेति शक्तिः महादेवायेति कीलकं श्री साम्बसदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषट्। निरूढपशुबन्धात्मने कवचाय हुं। ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट्। सर्वकृत्वात्मने अस्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम् आपाताळनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकान् जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डव्याप्तदेहावसितैर्मरुचा भासमाना भुजङ्गैः कण्ठे कालाकपर्दा कलितशशिकला चण्डकोदण्डहस्ताः रक्षा रुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम्। शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो दैशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूव चेतनो शिवा शरव्याया तवतया नो रुद्रमणय। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ता विचाकशीः। यामिषुं गिरिशन्तहस्ते बिवर्षस्तवे शिवाङ्गिरित्रतां कुरु मायिपुंसि पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असद्। अद्य वोचतति वक्ता प्रथमो दैव्यो विषक्। अहीगश्च सर्वान् जन्मयन् सर्वाश्च यातु धान्या। असौ यस्ताम्रो अरुण उदबभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अमितो दिक्षुश्रिता सहस्रशो वैशाखं हेडधीमहे। असौ यो वसत्पतिनीलग्रीवो विलोहितः। उदैनं गोपा अदृशन्नदृशन्नुदहार्यः। उदैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अतो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्च तन्मनस्त्वमुपयोरात्मियोर्याम्। याश्च ते हस्त इषवः पराता भगवो वप। अवदत्य धनुस्त्वगुं सहस्राक्षशतेषु ते। निशीर्यशल्यानां मुखा शिवो नः सुमना भव। बीज्यं धनुः कपर्दिनो विशल्यो बाणवागुं उत। अनेशन्नस्येषव आपुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्वायुधायानाथाय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अतो य इषुधिस्तवारे अस्मन्निदेहितम् शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्रिषीमते पदीनां पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथापिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुरुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्ववद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः। नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगडाभ्यश्च ब्रह्मतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शतिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो वीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे राजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्पाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय। पुरुषाय चावविन्दते च नमो बर्हिणे च वरूदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च सुषेणाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्णवे च प्रमृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु दिमते च नमस्तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुतन्मने च नमः श्रुत्याय च पत्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाभ्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च नभ्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमस्तेत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च आलाद्याय च नमः षष्ट्याय च वेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः किकुञ्चिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्भ्याय च गेह्याय च नमः काट्याय च गर्भरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसभ्याय च रस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलभ्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशब्दाय च नमो अगुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वकेभ्यो नमः आनिर्हतेभ्यो नमः आमीवकेभ्यः ग्रामे अन्धसस्पदे दरिद्रं नीललोहित येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममद् या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने जयद्वीराय प्रवरामहे महिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छं च योश्च मनुरायते पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानमुक्षन्तमुदमान उक्षितम् मानो वलीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्रवीर्य मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु वीरान्मानो रुद्रवामितो वधीर्अविष्मन्तो नमसा विधेमते आराध्ये गोघ्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूह्यता च नः शर्म यच्छद्विबर्हाः स्तुहि श्रुतं कर्त सतं युवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव वन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मतिरगायोः अवस्थिरामनवद्भ्यस्तनुष्वमीड्वस्तोकायतनयाय मृडय मीडुष्टमशिवतम शिवो नः सुमना भव परमे वृक्षायुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विगिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निव वन्तु ताः सहस्राणि सहस्रदा बाहुवोत्सव हेतयः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे तरिष्ये भवादधि। नीलग्रीवा शितिकण्ठाः शर्वा अधरक्ष्ममाचराः नीलग्रीवा शितिकण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां परिरक्षय ऐलभृदायभ्युतः ये तीर्थानि प्रचरन्ति सृगावन्तो निशङ्किणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये ये दिवि येषामन्नं वातो वर्षमयवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु देयं दिक्ष्मो यश्च नो प्रेष्ठितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् चञ्च मे देवा वर्धन्तु मां किलः धुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे भीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे वरुगुंषि च मे शरीराणि च मे ज्यैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मेऽम्बश्च मे हेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वशश्च मे ऋषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे विद्धं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुकृतं च मे सुभदं च मरुद्धं च मरुद्धिश्च मे कृतं च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नुकामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भरश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीलं च मे लयश्च मरुदं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सवीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च महौद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे भूयवाच्च मे ननं च मे शुश्च मे व्रीहयश्च मे यवाच्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे। ॐ शान्ति शान्ति शान्तिः। हर हर नमः पार्वतीपतये। हर हर महादेव। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवउतो दैशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूव ते तनुः। शिवा शरव्याया तपतया नो रुद्रमृडय। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नः सनुवाशं तमया गिरिशं ताभिचाकशीः। या विषुं गिरिहन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रतां कुर्माहि पुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्यो विषक् अहीकृश्च सर्वान् जम्पयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणोदबभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रुतात् सहस्रशो वैशाखुं हेडधीमहे असौ यो वसत्पतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वा भूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुपयोराग्नियोर्भ्यां याश्च ते हस्त इषवः पराता भगवो मम अवतत्यधनुष्वं सहस्राक्षसतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यं धनुः कपर्दिनो विशल्यो बाणपादुं उत अनेशन्नस्येषव आपुरस्य निषङ्गतिः या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तया अस्मान् विश्वतस्ममयक्ष्मया परिभुज नमस्ते अस्वायुधायानातदाय दुष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यविशुधिस्तवारे अस्मन्निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्चराय त्विषीमते पदीनां पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ददामिने क्षेत्राणां पतये नमो नमः सूदाय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दय देवतीनां पतये नमो नमः कृष्णवीराय धावते सत्त्वनां पतये नमः। नमः सहमानाय दिव्यादिन आव्यादिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्वेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रिकाभिभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाभिभ्यः शवो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यः शवो नमो नमः आयच्छद्भ्यो विविधद्भ्यः शवो नमो नमोऽस्यद्भ्यो विद्यद्भ्यः शवो नमो नमः आसीनेभ्यः शयानेभ्यः शवो नमो नमः स्वभ्यो जाग्रद्भ्यः शवो नमो नमः तिष्ठद्भ्यो धावद्भ्यः शवो नमो नमः सभाभ्यः सभापतिभ्यः शवो नमो नमो अश्वेभ्यो अश्वपतिभ्यः शवो नमः। नमः व्याधिनीभ्यो विविद्यन्तीभ्यः शवो नमो नमः उग्राभ्यः शवो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यः शवो नमो नमो प्रादेभ्यो प्रादपतिभ्यः शवो नमो नमो गणेभ्यो गणपतिभ्यः शवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यः शवो नमो नमो महद्भ्यः क्षुल्लकेभ्यः शवो नमो नमो रथिभ्यो रथेभ्यः शवो नमो नमो रथेभ्यो रथपतिभ्यः शवो नमो नमः सेनाभ्यः सेनानिभ्यः। वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यः श्वलेभ्यश्च वो नमो नमः श्वभ्यः श्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मेरुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवेदाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्म्याय च अवस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापकल्पाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः शोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरदाय च नमः शूराय च वभिन्दते च नमो बर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृताय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु दिमदे च नमस्तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च दीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वाद्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्याय च कूल्याय च नमः पार्याय च वाद्याय च नमः प्रतरणाय चोत्तरणाय च नमः आदाद्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः किकुंशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्त्यये च नमो कोष्याय च गृह्याय च नमः स्थल्याय च लेख्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पादुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोक्याय चोलप्याय च नमः ऊर्याय च सूर्याय च नमः पर्ण्याय च पर्णशभ्याय च नमो बघुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमो वक्खिलिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो निचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ग्रामे अन्धसस्पदे दरिद्रं नीललोहित येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममद् या ते रुद्रशिवा तनूः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रवरामहे मजिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नातुरम् मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यश्च योश्च मनुरायजे पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुदमानो अर्पकं मानमुक्षन्तमुदमानमुक्षितम्। मानोवतीः पितरं मोदमातरं प्रियामानस्तनुवो रुद्रैरिव मानः शोके तनये मान आयुषि मानो गोषु मानो अश्वेषु वीरान्मानो रुद्रवामितो वधीर्हविष्मन्तो नमसा विधेमते। आरात्ते गोघ्न उत पूरुषग्ने क्षयद्वीराय सुन्नमस्मे ते अस्तु। रक्षा च नो अधिचदेव ब्रूह्यदा च नः शर्म यच्छद्विबर्हाः। सुविश्रुतं गर्तसदं युवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु सेनाः। परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः। अवस्थिरा मघवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडय। मीरुष्टमशिवतम शिवो नः सुमना भव। परमे वृक्षायुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि। विकिरित विलोहित नमस्ते अस्तु भगवः। यास्ते सहस्रकुम्भेतयोन्यमस्मन्निव बन्धुताः। सहस्राणि सहस्रदा बाहुवोस्तव हेतयः। तासामीशानो भगवः पराचीना मुखाकृति। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः। तेषां सहस्रयोजने वदन्मानि तन्मसि। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवा श्रीकण्ठाः शर्वा अधक्षमाचराः। नीलग्रीवा श्रीकण्ठादिवं रुद्रा उपश्रुताः। ये वृक्षेषु सस्मिञ्चरा नीलग्रीवा विलोहिताः। ये भूतानामधिपतयो विशिखासक्तमर्दिनः। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये पतां परिरक्षय ऐलभृदाय अभ्युदः। ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः। य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे। तेषां सहस्रयोजने वदन्मानि तन्मसि। नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षयवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिष्मो यश्च नो द्वेष्टितं भोजं भेददामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। अश्मा च मे मृत्तिका च मे गिरेश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीतञ्च मे त्रिपुश्च मे क्षामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्णवच्चञ्च मे कृष्णवच्चञ्च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां। वित्तञ्च मे विद्धिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेऽधिपतिश्च म उपागुंसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्दी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्न्यश्च मे वैश्वदेवश्च मे मरुद्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे आर्योजनश्च मे इत्मश्च मे बर्हिश्च मे वेदिश्च मे। उष्णियाश्च मे सृशश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृश्च म आदवनीयश्च म आग्नेयं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे ववृतश्च मे स्वकाकारश्च मे। ॐ शान्ति शान्ति शान्ति। हर हर नमः पार्वतीपतये। हर हर महादेव। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो जैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदये नमः। यादैषु शिवतमा शिवं बभूव चेतनुः। शिवाशरभ्याया त्वया नो रुद्रमृडय। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ता विचाकशीः। या विषुं गिरिशन्तहस्ते विवर्षस्तवे। शिवां गिरिदतां कुरु माहिगुंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वविद्जगदयक्ष्मगुं सुमना असद्। अध्यवोचदधिवक्ता प्रथमो देव्यो विषक्। हरिश्च सर्वान् चम्पयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणोदवृत्सुमङ्गलः। ये चेमागुं रुद्रा अमितो दिक्षु सुदा सहस्रशो वैशाखुं हेडवीमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उदयनं गोपा अदृशन्नदृशन्नुदहार्यः। उदयनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुपयोराग्नियोर्यां। याश्च देहस्तैषवः पराता भगवो वप। अवदत्य धनुस्त्वगुं सहस्राक्षगतेषु ते। निशीव्य शल्यानामुखा शिवो नः सुमना भव। विद्यन्तनुः कपर्दिनो विशल्यो बाणवादुम् उत। अनेशन्नस्येषव आपुरस्य निषङ्गतिः। या ते हेतिर्वीडुष्टमहस्ते बभूव ते तनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते स्वायुधायानाददाय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अतो यविषुदिस्तवारे अस्मन्निदेहितम्। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सस्मिञ्जराय त्विषीमते पतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः। सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिकाय कक्षाणां पतये नमो नमो भुवन्तये वायुवस्कृतायौषधीनां पतये नमो नमः। उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः। कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः। खगुवाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः। सृकाविभ्यो जिगागुं तद्भ्यो मृष्णतां पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः प्रकृतानां पतये नमो नमः। उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः। इषुमद्भ्यो धन्वाविभ्यः शपो नमो नमः। आतन्वानेभ्यः प्रतिदत्त। दानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमो उगडाभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीघ्र्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्पाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चापबिन्दते च नमो वर्मिणे च वरूदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्टवे च प्रभृताय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वश्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वाद्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्खाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रधरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ठ्याय च वेन्याय च नमः श्रियत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो कोष्याय च गृह्याय च नमः स्तल्प्याय च एक्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पापुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्णाय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वकेभ्यो नमः आनिर्हतेभ्यो नमः। दधामि वर्केभ्यः ग्रामे अन्धसस्पदे दरिद्रन्नीललोहित येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चनामवद् या ते रुद्रशिवा तनो शिवा विश्वाह वेशति शिवा रुद्रस्य वेशति तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रवरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्च मनुरायते पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानौक्षन्तमुतमानो उक्षितम् मानो वदेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्रवीर्यः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषुरीर्यः वीरान्मानो रुद्रभामितो वदेर्अविष्मन्तो नमसा विधेमते आरात्रे गोघ्नौतपूरुषग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधिजदेव ब्रूह्यदा च न शर्म यच्छद्विबर्हाः सुरेषुतं कर्तसतं युवानं मृगर्ण भीमोपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निववन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामनवद्यस्तनुष्वमेड्वस्तोकाय तनयाय मृडय मीडुष्टमशिवतम शिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृत्यं वदान आचर पिनाकं बिभ्रदाकैः विकिरितविलोहित नमस्ते अस्तु भगवः दासे सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याः तेषां सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवा श्रीकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवा श्रीकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु पिबतो जनान् ये पदां पतिरक्षयाय पिलः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रामितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्वसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि ये चामन्नं पातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोत्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिष्मो यच्च नो द्वेष्टि सम्भोजं ददामि त्र्यम्बकमीलामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टुयस्सुषुसुरं वायो विश्वस्य क्षयति वेशदस्य यक्ष्वामहेशौ मनसाय रुद्रं नमो देवमसुरन्दुवस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं जीवाभिमर्शनः ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। सदाशिवोम्। अग्निश्च मे धर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे शमेदश्च मे पृथिवी च मे दिशिश्च मे द्यौश्च मे शक्वरीरन्दुलयो दिशश्च मे यज्ञेन कल्पन्तां वृक्ष मे साम च मे सोमश्च मे युश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतं च मे होरात्रयो वृष्ट्या बृहद्दतं करे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिविच्च मे त्रिवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पट्टवाच्च मे पट्टौही च मौक्षा च मे वशा च मर्षभश्च मे वेहश्च मे नट्वाञ्च मे धेनुश्च आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे षट्चत्वारिंशच्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्निश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनिर्बृहस्पतिरुक्तामदानि शकं विश्वे देवासोक्तवाच पृथिवीमा धर्मामाहिकं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा भवन्तु शोभायै पितरो नुमदन्तु। ॐ शान्ति शान्ति शान्ति। ॐ अग्निहोत्रात्मने दशपूर्णमासात्मने स्मृते स्वाहा चातुर्मास्यात्मने चिकायै वषट् निरूपणिबन्धात्मने कवचाय हुं ज्योतिषोमात्मने नेत्रत्रयाय वौषट् सर्वकृत्वात्मने अस्त्राय वट् भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम् आपाताळनवत्सलाब्जभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिवसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीक्षितसिद्धये ध्रुवपदं विप्रो विकिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहावधितहिमरुचा भासमाना भुजङ्गैः कण्ठे काला कपर्दा कलितशशिकला चण्डकोदण्डहस्ता रक्षा रुद्राक्षमाला प्रकटितविभवाञ्जाम्बवा मूर्तिभेदाः रुद्रासी रुद्रसूक्तं प्रकटितविभवान् प्रयच्छन्तु सौख्यम्। ॐ शान्ति शान्ति शान्ति। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो कृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं तदामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागच्छ पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भूतैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने हरि तस्मात् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिष्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम्। ग्रीष्म इद्मः शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिधकृताः देवायज्ञं तन्वानाः अबद्धं पुरुषं पशुं यज्ञं परीषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्चये तस्मात् यज्ञात् सर्वभूतः संवृतं वृषराज्यं पशुभिश्चाभिश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चये तस्मात् यज्ञात् सर्वभूतः पृथुसामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्माद् जायत तस्मादश्वा अजायन्त एकेशो भयादतः गावो हजज्ञिरे तस्मात् यस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्येद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णो समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते नाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋषाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे रीक्षते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाण अमुं मनीषाण सर्वं मनीषाण सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति हरिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यगोमुखम् अधो निष्ठावितस्यान्तेनाभ्यामुपतिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाविस्तृतं पत्याकोशसन्निभं तस्यान्ते सुचिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमदशायीरश्मयस्तस्य सन्ततः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखे वभास्वरः नीवारशूकवत्तन्वी पीताभा स्वत्यनूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्रः सोऽक्षरः परमस्वराट् सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोर्नुतं वीर्याणि प्रवोचय्य पार्थिवानि विचक्रमाणस्तेजोरुगायो विष्णोराटमसि विष्णोः पृष्ठमसि विष्णोः स्तो विष्णोः स्योरसि विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे त्वा। ॐ शान्ति शान्ति शान्तिः। आविर्गीर्भिर्यदतो नमो नमाप्याय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुदासि भूयिष्ठभाजो वदते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ।